वंदे संस्कृत मातरम् स्वस्ति श्री शुभकृत नाम संवत्सरस्य फल्गुन शुक्ल षष्ठ्याः आदिवासरस्य तदनु त्रयोविंशत्युत्तर द्विसहस्रतम वर्षस्य फेब्रवरी षड्विंशतितम दिनांकस्य वार्तासु भवतां सर्वेषां हार्दं स्वागतम्। संप्रति वार्ताः श्रूयन्ताम् प्रवाचिका अनन्या कनिगल्पुला, वार्ता संपादकः सामल मोहनः। अद्यतन वार्ताः। जापान देशे ह्यः रात्रौ स्वल्प भूकंपः अभिभूतः। समुद्रतीर प्रांतेषु विद्यमानाः जनाः भूकंपात् भयभीताः भूत्वा गृहेभ्यः बहिः धावितवन्तः। रिक्टर मापिकायां भूकंप तीव्रता 6.1 आसीत् इति वैज्ञानिकाः ह्यः सूचितवन्तः। भारतस्य वंदे भारत रेल्यानस्य विषये प्रपंचस्य 18 देशेषु चर्चा प्रचलति। भारतदेशः पूर्वं रेल सांकेतिकतां विदेशेभ्यः स्वीकरोति स्म, किन्तु अधुना अस्माकं देशः स्वयं समृद्धिं साधितवान् इत्येवं रेल मंत्री अश्विनी वैष्णव महोदयः ह्यः सूचितवान्। गुजरात राज्यस्य महुडी ग्रामस्य खुशाल भिल नाम कृषकः स्वपत्न्या सह स्वीय ग्रामे जलसमस्यां निवारयितुं चतुर्मासाः यावत् परिश्रमं कृत्वा 40 पदानां गभीरं कूपमेकं खनित्वा ग्रामाय जलं प्रदाय अधुना विशेषख्यातिं प्राप्तवान्। भारतस्य नीति आयोग सदस्यः वीके पॉल महोदयः भाग्यनगरे संचाल्यमाने बायो एशिया संगोष्ठ्यां ह्यः भाषणं कुर्वन् अग्रे भारते पशूनां कृते अपि आधारपत्रकं प्रदाय तेषां विवरणानि डिजिटलाइज कृत्वा संरक्षेम इत्येवं सूचितवान्। आंध्र प्रदेशस्य तिरुमल क्षेत्रे प्रकृत्याः परिरक्षणार्थं टीटीडी संस्था भक्तेभ्यः लड्डूक विक्रयण केन्द्रेषु तालवृक्षपत्रैः विनिर्मितेषु करंडकेषु प्रसादं प्रदातुं ह्यः निर्णयं स्वीकृतवती। एतेन एतेषां निर्माणकर्तारः अपि लाभान्विताः भविष्यन्ति इति। तेलंगाणायाः संस्कृत भारती अद्य पत्रालय द्वारा संस्कृत विभागस्य परीक्षां संचालयति। अस्मिन् अवसरे प्रवेशा परिचया शिक्षा कोविदा इत्येतेषां प्रायः 600 छात्राः विविध परीक्षा केन्द्रेषु परीक्षां लिखन्ति इति। भारतस्य इसरो अंतरिक्ष परिशोधना संस्थायाः अध्यक्षः श्रीमान् सोमनाथ महोदयः ह्यः तेलंगाणायाः भाग्यनगरस्य पटान चेरुवु समीपे मंजीरा मिशन बिल्डर्स द्वारा विनिर्मितस्य SCM फैब्रिकेशन आविष्कृत्य भाषणं कुर्वन् अस्मिन् त्रयोविंशत्युत्तर 2000 वर्षे एव मानव सहितं गगन ज्ञान प्रयोगं करिष्यामः इत्येवं सूचितवान् इति वार्ताः। अद्यतनं सुभाषितं त्वरितं जीवितं याति त्वरितं याति यौवनं त्वरितं व्याधिरभ्येति तस्मात् पूज्यः पिनाकधृक्। भावः जीवितं यौवनं चापि त्वरया विनश्यतः शीघ्रतया व्याधिः अपि आयाति, अतः कालयापनं त्यक्त्वा भगवतः आराधनं करोतु इति।